अनित्यं युद्धपरिश्रान्तं समरे स्थितया स्थितं रावणं साप्रदो दृष्ट्वा आय समुपस्थितं दैवतैश्च समागम्य दृष्टुमप्यागदोरणम् वागम्य प्रवीतापम् अगस्त्यो भगवान् ऋषिः राम राम महोबाहो शृणु पूज्यं सनातनम् येन सर्वानरीर्वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वसद्भुविनाशनम् यावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्तासोहप्रशमनम् आयुर्वर्धनमुत्तमम् तस्मिन्मन्दं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करं भुवनेश्वरम् सर्वदेवात्महामहोघ्नेशः तेजस्वी रश्मि पावनः एष देवासुरगणान् लोकान् वादिकमस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्ध प्रजापतिः महेन्द्रो दनतकालो यमः सोम अयं महामतिः सर्वोपसमस्ताद्य अस्मिनो मरुदो मनुः वायुर्वग्नि प्रजाप्राणः सुगन्धा प्रभाकरः आदित्य सविता सूर्यः तकपूषः कवस्मान् वर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरितस्व सहस्राक्षि सप्तसप्तिर्मनीषिमान् वीरोन्मदनसम्पूर्ण मार्ताण्ड अंशुमान् हिरण्यहर्भस्थिरः कमलो भास्करो हरभिः अग्निगर्भो देवः शिशिरनाशनः सोमनादस्तमोपेति ऋग्यजुस्सामपारः कणवृष्टिरभामित्रो प्लवङ्गमः आदवी मण्डली मृत्युः पिङ्गळ सर्वधापनः कविर्विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रगृहधाराणाम् अधिपो विश्वभावनः तेजसामवि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानापतये नाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सकस्रांशो आदित्याय नमो नमः नमः भुक्ताय वीराय कारन्दाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानासुदेशाय सूर्य आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः अभोक्ताय जिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषापतये नमः सप्तसामीकराभाय वक्रये विश्वकर्मणे नमस्तमो विदिग्धाय तपये लोकसाक्षिणे आस्यत्येष वैभूतं तदैव सुजति प्रभुः पायत्येष तमत्येष वर्षत्येष कमस्तिभिः एष सुप्तेषु जागर्ति उदेषु परिणितः एष एवाग्निहोत्रं च फलं सैवाग्निहोत्रिणां यथा च कृतवश्चैव ऋतूनां बलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु धातारेषु वयेषु च भूतयन् पुरुषगच्छिन्ने नाभासीतदि राघव यस्मै नमो एकाग्रो देवदेवं जगत्पतिम् एतद्विकृतं जप्त्वा येषु विजयिष्यसि अस्मिन् सने महाबाहो रावणं तं वदिष्यसि एवमुक्त्वा तदागतो जगाम च यदा गतम् एतच्छ्रुत्वा महातेजा तत्तशोकोपावन्तदा कारयामास सुग्रीवो राघवप्रेतात्मवान् आदित्यं प्रेक्षितत्वा तु परं हर्षमवाप्तवान् त्रिरासं यशुषत्पूर्वा तनुराधाय वीर्यवान् रावणं प्रेषकृतात्मा बुद्धाय समुपागमते सर्वज्ञेन महता पते तस्य कृतो भवते अतरविरवदन्निरीक्ष्य रामम्
उदितमना परमं प्रकृष्यमानः किसी सर्वदि संशयं विदित्वा स्वरगणमध्यगतोपसस्मरेति श्री आदित्यकृतयं समाप्तम्।